ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अजन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चतुर्थः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र अस्माभिः दुह इति यः शब्दः साधितः तस्य अन्यानि सर्वाणि अपि रूपाणि दृष्टानि, प्रथमाविभक्तितः सप्तमीं विभक्तिं यावत्। सप्तमी बहुवचने धृक्षु इति रूपं भवति इत्यपि तत्र दृष्टं। तदनन्तरं तत्र सूत्रं पठितं वा दृह मुह शृणुः शृणिहाम् इति। नाम अत्र ये पठिताः चत्वारः धातवः ते क्विपि परतः प्रातिपदिकत्वेन यदा अस्माकं सविधलब्धाः भवन्ति तर्हि तेषां यः हकारः तस्य हकारस्य विकल्पेन तत्र घत्वं भवति। अतः तत्र सूत्रार्थः दृष्टः येषां हस्य घः वा झलि पदान्ते च, नाम झलि परतः पदान्ते च विकल्पेन घत्वं भवति इति। अतः पक्षे ढः अपि भवति, अतः घत्वपक्षे प्रथमाविभक्तेः एकवचने अथवा झलि अथवा पदान्तत्वं यत्र यत्र अपि लभ्यते तत्र रूपद्वयम् अत्र अस्माकं कृते लब्धं भवति। तत्र प्रथमाविभक्तेः एकवचने तावत् धृक् धृग् इति रूपद्वयं लब्धं, धृट् धृड् इति च तत्र ढत्वपक्षीयं रूपद्वयं लब्धम्। आहत्य चत्वारि रूपाणि अत्र अस्माभिः दृष्टानि। एवञ्च भ्यामादौ अपि तत्र रूपद्वयं दृष्टम् अस्माभिः, धृग्भ्यां धृड्भ्याम् इति। तत्र तु चत्वारि रूपाणि न भवन्ति, यतोहि धृग्भ्याम् इत्यत्र धृग् इत्यस्य वावसाने इत्यनेन वैकल्पिकचर्तं कृतं चेदपि तस्य भ्यामि परतः पुनः जष्टस्य प्रवृत्त्या तदेव रूपं लब्धं भवति इति एव स्यात् इति अहं चिन्तयामि। तत्र चत्वारि रूपाणि न सम्भवन्ति। तत्र रूपद्वयमेव, घत्वपक्षे धृग्भ्यां, तदभावपक्षे धृड्भ्याम्। एवञ्च अन्येषामपि अस्माभिः अत्र शब्दानाम् अर्थात् मुह इत्यस्य, शृणुः इत्यस्य, श्निः इत्यस्य च इत्येतेषां शब्दानाम् अपि रूपाणि तत्र अस्माभिः दृष्टानि। यद्यपि सूत्रे द्रुह तत्र अकारः दृश्यते अ इति, वस्तुतः तथा न, हकारान्तः एव सः शब्दः, उच्चारणसौकर्यार्थं तथा तत्र अकारः पठितः वर्तते इति चिन्तयन्तु। मुह अर्थात् मुह् हकारान्तः एव, श्णिः शृणुः अर्थात् शृणुः हकारान्तः एव, एवमेव श्णिः अर्थात् श्णिः इति हकारान्तः एव शब्दः सहसः अस्माभिः गृहीतः। सर्वाणि अपि रूपाणि च अत्र अस्माभिः साधितानि। समीचीनम्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिद्वयम् अस्माभिः इत्थं पठितं। तत्र अन्ते किमुक्तमिति चेत् चर्त्वस्य असिद्धत्वात् चयो द्वितीयाः इति तकारस्य थो न भवति, न पदान्तात् इति ष्टुत्वं न। एवं खलु, न पदान्तात् इति ष्टुत्वं न, नाम ष्टुत्वं न भवति। तत्तु पठितम् अग्रे। धृट्स्विति दृढभावे रूपं हस्य ढः भष्भावः ढस्य जष्ट्वेन डः तस्य चर्त्वेन टः एवमिति। अर्थात् एवं रीत्या, नाम यथा द्रुहधातोः रूपाणि साधितानि तद्वत् अन्येषामपि रूपाणि अत्र सिद्ध्यन्ति इति भावः। एवं तत्र उक्तं भष्भाववर्जमिति शेषः इति पठितम्। इमाः
तयः गतपाठस्य अन्ते अस्माभिः तावत् अत्र दृष्टाः। अधुना अग्रिमः पाठः, अयं पाठः गतपाठः चतुर्थः पाठः आसीत्। इदानीं पञ्चमः पाठः अस्य प्रकरणस्य हलन्तपुल्लिङ्गप्रकरणस्य अस्माकं क्रमे तत्र अग्रे भवति आरब्धः। समीचीनं। तत्र कथयति विश्वं वहति इत्यर्थे, नाम अग्रे यत् पठनीयम् अस्ति अस्माभिः तस्य पृष्ठभूमिः उच्यमाना वर्तते। विश्वं वहति इत्यर्थे भजोणुः इत्यतः णुः इत्यनुवृत्तौ वहश्च इति णुः। एवं किल? पश्यन्तु, अर्थः कः अपेक्षितः? विश्वं वहति इति। वह प्रापणे इति धातुः भवति। विश्वं वहति इत्यर्थे भजोणुः इति सूत्रम् अष्टाध्याय्यां यदि पश्यामः, तृतीयाध्याये ततः कथयति इतः णि इत्यनुवृत्तौ, नाम णिः इत्यस्य अनुवर्तनं भवति। णि प्रत्ययस्य सर्वलोपि प्रत्ययः भवति अयमपि। सम्यक्। णिः इति अनुवृत्तौ वहश्च इति णिः, वहश्च इत्यनेन सूत्रेण तत्र णि प्रत्ययः भवति। विश्वम् इति उपपदे सति वह प्रापणे इति धातोः। तर्हि का स्थितिः जायते? विश्वं विश्व अं वह णि। सम्यक्। उपपदसमासः भवति अत्र, प्रातिपदिकसंज्ञा भवति, सुब्लुक् भवति। विश्व एतदनन्तरं यः अम् इति प्रत्ययः भवति तस्य लोपः भवति। अर्थात् शब्दः कथं, नाम पठिष्यमाणः शब्दः यः पठिष्यते अस्माभिः तस्य शब्दस्य सिद्धिः कथम् इत्यस्ति उच्यमानम्। सम्यक्। कथयति णकारः इत्, णि इति प्रत्यये यः णकारः भवति तस्य इत् संज्ञा भवति। सम्यक्। वेर्लोपः अर्थात् वेरप्रत्ययस्य इत्यनेन लोपः भवति। का स्थितिः जाता? विश्व वह तावदेव। अग्रे कथयति णि इत्यत्र यः इकारः वर्तते सोऽपि इत्संज्ञकत्वात् लुप्यते, तस्यापि स्थितिः अत्र न भवति खलु। अग्रे कथयति अत उपधायाः इति वृद्धिः, अर्थात् विश्ववः इत्यत्र वः इति यः वर्तते धातुः तस्य उपधावर्णः यः वर्तते अकारः, तस्य अकारस्य वृद्धिः भवति। अर्थात् तस्य स्थाने आ इति वर्णः आगच्छति। सम्यक्। अतः विश्ववाह् तदेव अग्रे कथयन्नस्ति। अत्र उपपदसमासः वर्तते। उपपदमतिङ् इति समासेषु अस्माभिः तत्पुरुषसमासस्य कश्चन भेदः पठिष्यते अग्रे। समीचीनम्। अग्रे कथयति विश्ववाह् इति रूपं, विश्ववाह् इति च रूपं तत्र सिद्धं भवति। एवं खलु। तत्र इदं यद्रूपं वर्तते विश्ववाह् इति, एवं किल। वस्तुतः इदं तु मूलप्रातिपदिकं वर्तते, मूलशब्दः एषः वर्तते। विश्ववाह् इति रूपम् अर्थात् विश्ववाह् इति शब्दः सिद्धः भवति। विश्ववाह् इति कथं सिद्ध्यति इति एतावता अस्माभिः अत्र साधितम् अथवा दृष्टं वर्तते। सम्यक्। कथयति ततस्सोः, नाम सुप्रत्ययः भवति। विश्ववाह् सुप्रत्ययः। सम्यक्। कथयति हल्याभ्यो दीर्घात् सुदिस्य प्रयुक्तं हल् इति लोपे, नाम सोर्लोपः भवति। का स्थितिः जाता? विश्ववाह् इति स्थितिः जाता। कथयति होढः इति ढत्वे, होढः इत्यनेन हकारस्य स्थाने ढत्वं भवति। विश्ववाढ् इति भवति, यथा लिह् इत्यत्र लिढ् इति कृतं खलु तद्वत् ढत्वे। कथयति वावसाने इति च्यर्त्वविकल्पे, वावसाने ततः पूर्वं जष्त्वम् अत्र कर्तव्यं।
एवं खलु। विश्ववाड् इति जायते, तदनन्तरं वावसाने इत्यनेन चर्तुस्य विकल्पः भवति। अतः तत्र विश्ववाट् विश्ववाड् लिट् लिड् इतिवत् रूपद्वयं प्रथमाविभक्तेः एकवचने लभ्यते। विश्ववाट् विश्ववाड् एतद् मूले नास्ति। कुतः? सामान्यत्वात्। अध्येतारः मूलशब्दं यदि ज्ञातवन्तः भविष्यन्ति तर्हि एतद् रूपद्वयं तु सरलतया एव ते साधयितुं शक्ष्यन्ति, तत्र तु नास्ति क्लेशः। सम्यक्। द्विवचने विश्ववाहौ इति रूपं भवति, बहुवचने विश्ववाहः इति रूपं भवति। नास्ति तत्र विशेषः, हकारस्य धत्वञ्च अपि तत्र न भविष्यति। एवं खलु। ततः संबोधनं हे विश्ववाट् हे विश्ववाड् इति एकवचने रूपं, द्विवचने हे विश्ववाहौ, बहुवचने हे विश्ववाहः, एवं रीत्या रूपाणि संबोधने भविष्यन्ति। द्वितीया विभक्तेः एकवचने किं रूपं भविष्यति तद् कथयति व्याख्याता। किं? विश्ववाहम्। विश्ववाह शब्दात् अं प्रत्ययः किमपि न, मेलनीयं तावदेव। विश्ववाहम् इति रूपं तत्र सिद्धं भवति। एवं किल। द्विवचने विश्ववाहौ यथा पूर्वं तद्वत् कथयति। इति सुटि नाम सु औजस् अम् औट् इति पञ्चसु प्रत्ययेषु परतः रूपाणि सुगमत्वात् उपेक्ष्य, नाम सरलानि एव सन्ति, अत्र किम् अस्ति, अत्र किं वक्तव्यम् इति तेषाम् उपेक्षां कृत्वा, नाम अत्र यत्किमपि उक्तं वर्तते तत्सर्वं पूर्वम् उक्तमेव वर्तते। अतः तत्र चिन्तनेन प्रयोजनं नास्ति, वृथा द्विरुक्तिः भविष्यति अथवा वृथा गौरवं भविष्यति। परन्तु अस्मदादिभिः तु अवगन्तव्यं श्रोतव्यं च। सम्यक् कथयति। उपेक्ष्य शसादौ अचि, नाम शस् टाभ्यां भिस्, शस् प्रत्ययतः आरभ्य अचि, नाम अजादिविभक्तिः यदा परतः भवति अथवा अच् परतः भवति तदा सम्प्रसारणकार्यं वक्ष्यन्, नाम सम्प्रसारणं भविष्यति, सम्प्रसारणसंज्ञां दर्शयति। एवं खलु। तत्र रूपं साधनीयम् अस्ति अस्माभिः तृतीयाविभक्तेः एकवचने, नैव द्वितीयाविभक्तेः बहुवचने रूपं साधनीयं वर्तते। विश्वौहः इति। तत्र केचन विशेषाः सन्ति। तत्र आदौ सम्प्रसारणं भविष्यति, तदनन्तरं वाह ऊठ् इति सूत्रं पठिष्यते, सम्प्रसारणाच्च इति सूत्रं पठिष्यते। त्रीणि सूत्राणि अग्रे इतोपि पठनीयानि वर्तन्ते। ततः परमेव वयं द्वितीयाविभक्तेः बहुवचनस्य विश्वौहः इत्यस्य रूपस्य सिद्धिं कर्तुं शक्ष्यामः, नान्यथा। समीचीनं। कथयति। सम्प्रसारणसंज्ञां दर्शयति सूत्रं वर्तते। किम्? इज्ञणः सम्प्रसारणम् इत्यस्ति। वयं पश्यन्तः स्मः प्रथमाविभक्तेः, क्षन्तव्यः, प्रथमाध्यायस्य प्रथमपादस्य 45 इदं सूत्रं भवति। सुपरिचितं सूत्रं, बहुधा अर्थात् असकृत् अस्माभिः तत्र व्याख्यानादिषु इदं सूत्रं पूर्वं श्रुतं वर्तते। सम्यक्। कथयति। तत्र इक् इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। यणः इति षष्ठ्यन्तं भवति, षष्ठीविभक्तेः सत्यम् एकवचनान्तमेव। सम्प्रसारणम् इति च प्रथमान्तं पदं भवति। सूत्रे एव सूत्रार्थः सन्निहितः वर्तते। अत्र अन्यस्मात् सूत्रात् किमपि स्वीकार्यम् इति नास्ति अर्थकथनाय। सम्यक्। मूले पश्यन्तु। सूत्रार्थं व्याख्याता इङ्गितं करोति। यणस्थाने इति
यणः स्थाने प्रयुज्यमानः यः इक् सः सम्प्रसारणसंज्ञः स्यात्। सम्प्रसारणसंज्ञः इत्यत्रापि व्याख्याता अग्रे किञ्चन वचनं कथयिष्यति, नाम कञ्चन विशेषं कथयिष्यति, परन्तु ततः पूर्वं प्रकृते एतावत् अस्माभिः अवगन्तव्यम्। नाम यणं यः वर्तते तस्य स्थाने प्रयुज्यते यः इक्, सः सम्प्रसारणसंज्ञः स्यात्। एतेन सूत्रेण सम्प्रसारणं नाम किम् इत्येव उच्यते। कस्यचित् यणः स्थाने इग्विधानं यद् वर्तते तदर्थं तु बहूनि सूत्राणि अथवा अन्यानि सूत्राणि भविष्यन्ति। एवं खलु सम्प्रसारणविधायकानि सूत्राणि अन्यानि भविष्यन्ति। सम्प्रसारणं नाम किम् इति तु अत्र एव उच्यमानं वर्तते। एवं किल। अतः द्रष्टुं शक्नुमः यणः स्थाने प्रयुज्यमानः यः इक् नाम प्रयुज्यते यः इक् सः सम्प्रसारणसंज्ञकः स्यात्। एतावत् ज्ञातम्। इको यणचि इत्यस्य विपरीतं भवति अत्र। तत्र इकः स्थाने यण् भवति, अत्र यणः स्थाने इक् इति विधानं भवति, अथवा यद् यणः स्थाने इक् इति विधानं भवति तस्य सम्प्रसारणम् इति नाम भवति इति भावः। नाम एतेषाम् इकां सम्प्रसारणसंज्ञा वर्तते यदि एते इकः यणः स्थाने आगत्य तिष्ठन्ति तदा एतेषां सम्प्रसारणम् इति संज्ञा भवति। यत्र कुत्रापि विद्यमानः यत्र क्वापि विद्यमानः इक् सम्प्रसारणसंज्ञकः भवति इति तु नास्ति। एवं खलु। अतः तत्र कथयति अत्र केचन विशेषाः सन्ति अग्रे, नाम सूत्रार्थः कथं लब्धः अथवा सूत्रार्थसम्बद्धाः केचन ये विशेषाः सन्ति तान् विशेषान् अधुना अग्रे कथयन् अस्ति। कथयति यणः स्थाने इति व्याख्यानात् स्थानार्थलाभः। नाम यणः स्थाने इति अर्थः व्याख्यानबलादेव लभ्यते। नाम यणः स्थाने इकः अपेक्षिताः इति तत्र लक्ष्याणि दृष्ट्वा व्याख्यानं क्रियते, अपेक्षां दृष्ट्वा व्याख्यानं क्रियते इति भावः। कथयति षष्ठीस्थाने योग इति तु नयः भवति। एवं खलु। पूर्वपक्षी कथयन् अस्ति, भोः व्याख्यानात् स्थानार्थलाभः नाम मूले यदुक्तं यणः स्थाने इति एतादृशः अर्थः यः प्रकल्पितः सः अर्थः व्याख्यानबलात् सिद्ध्यति इति यत् कथ्यते, कुतः एवं कथ्यते? परिभाषा अस्ति खलु, अनुशासनम् अस्ति खलु अस्माकं सविधे षष्ठीस्थाने योग इति। तेन किं यणः स्थाने इति षष्ठ्याः श्रवणात् यणः स्थाने इति अर्थः नागच्छति वा? यणः इति षष्ठ्याः श्रवणात् यणः स्थाने इति षष्ठीस्थाने योग इत्यस्याः परिभाषायाः उपस्थित्या अर्थः न लभ्यते वा? इति चेत् न सत्यं, भवता सत्यमुक्तं, परन्तु तन्नात्र भवति। षष्ठीस्थाने योग इति तु नयः भवति। कुतः? अनुवादे परिभाषाणाम् अनुपस्थितेः। अयं विषयः क्वचित् पूर्वम् उक्तः, यद्यपि परिभाषा एषा अग्रे आगमिष्यति। नाम अनुवादे सति परिभाषाणाम् उपस्थितिः न भवति। अनुवादे सति अनुवादपक्षे परिभाषाणाम् अनुपस्थितिरेव भवति, उपस्थितिर्न भवति। तर्हि अत्र अनुवादः नाम कः? कीदृशः अनुवादः? अनुवादशब्देन कः अत्र विवक्षितः वर्तते? नाम यत्र किमपि विधानं क्रियमाणं वर्तते तस्य विधानस्य कृते किञ्चन नाम अपि उच्यमानं वर्तते। एतत् किम्? अनुवादः, अनुवचनं तत्र किमपि उच्यमानं वर्तते। इकः यण्, इको यणचि इत्यत्र इकः यण् भवति, परन्तु सः यण् कः इति विशेषेण तस्य अनुवचनं कृतं वा?
सः यण् टी संज्ञकः भवति, घुसंज्ञकः भवति, घिसंज्ञकः भवति, सम्प्रसारणसंज्ञकः भवति इति उक्तं वा? न खलु। अत्र तु तथा अस्ति। प्रकृते तु यणः इक् भवति, तच्च सम्प्रसारणं भवति, सम्प्रसारणसंज्ञकं भवति इत्येवं रीत्या प्रकृते अनुवादावस्था वर्तते। तत्र परिभाषाः नोपतिष्ठन्ते। किमर्थं नोपतिष्ठन्ते? तस्य प्रयोजनम् अन्यत्र वर्तते। तत् सद्यः न उच्यते। तत्र प्रयोजनानि सन्ति। एषः न्यायः एव वर्तते। अनुवादे परिभाषाणाम् उपस्थितिर्न भवति। अतः प्रकृते षष्ठीस्थानयोग इत्यस्याः परिभाषायाः उपस्थितिः न भवति। व्याख्यानबलादेव अत्र, यद्यपि अर्थः स एव, नाम यणः स्थाने यः इक् प्रयुज्यते तस्य सम्प्रसारणम् इति नाम भवति। अर्थः स एव, तथापि तस्याः परिभाषायाः अत्र प्रवृत्तिर्न भवति। अनुवादे परिभाषाणाम् अनुपस्थितिः इति न्यायस्य कारणात्। सम्यक् कथयति अग्रे। षष्ठी श्रुतौ षष्ठी श्रुतौ सर्वत्र व्याख्यानादेव। वस्तुतः षष्ठी श्रुतौ इति एकमेव पदं स्यात् इति चिन्तयामि। मम पुस्तके भिन्नतया पदद्वयं दृश्यते। अत्र षष्ठी इति एकं पदं दृश्यमानं वर्तते, श्रुतौ इति च अपरम् अन्यत्, अर्थात् भिन्नं पदं श्रूयमाणं वर्तते। तर्हि तत्र उच्यते षष्ठी श्रुतौ, अर्थात् षष्ठ्याः श्रुतौ श्रवणे सर्वत्र व्याख्यानादेव स्थानार्थलाभः सम्भवात्। नाम सर्वत्रापि व्याख्यानादेव स्थानार्थस्य तत्र कथयति स्थानार्थलाभसम्भवात्। तर्हि षष्ठ्याः श्रवणं यत्र यत्र जायमानं वर्तते तत्र तत्र यथा भवन्तः अत्र व्याख्यानादेव स्थानार्थस्य लाभम् अर्थात् प्राप्तिं कुर्वन्तः सन्ति, तर्हि तद्वत् सर्वत्रापि तादृशस्थानार्थलाभसम्भवात्। षष्ठीस्थाने योग इत्येतत्, नाम षष्ठीस्थाने योग इति या एषा परिभाषा वर्तते सा निर्दिश्यमानस्यादेशाः भवन्ति इत्येतदर्थमिति भाष्यसिद्धान्तितत्वाच्च। निर्दिश्यमानस्य आदेशाः भवन्ति इति च या परिभाषा वर्तते सा परिभाषा अस्माकं कृते नूतना नास्ति। एवं खलु। जरायाः जरसन्निकरस्याम् इति सूत्रपठनवेलायां तत्रापि निर्जरशब्दव्याख्यानावसरे निर्जरशब्द सिद्धेः समये निर्दिश्यमानस्य आदेशाः भवन्ति इति परिभाषा अस्माभिः पठिता वर्तते। अतः तर्हि नाम सर्वत्रापि यदि व्याख्यानबलादेव स्थानार्थग्रहणं भवति तर्हि षष्ठीस्थाने योग इति सूत्रं व्यर्थं खलु इत्येतत् व्यर्थं न। कुतः? तत्र निर्दिश्यमानस्य आदेशाः भवन्ति इति नियमस्य प्रकटनाय अथवा एतदर्थम् एतस्य ज्ञापनाय षष्ठीस्थाने योग इति सूत्रस्य प्रयोजनं वर्तते इति भाष्यसिद्धान्तः कृतः वर्तते। भाष्यसिद्धान्तितम् इदं वर्तते। समीचीनं। भाष्ये कथं सिद्धान्तितं वर्तते तदर्थं विस्तरज्ञानाय तु षष्ठीस्थाने योग इत्यत्र भाष्यम् अवगन्तव्यं। सद्यः व्याख्यात्रा यावदुक्तं तावद् अवगत्य अग्रे गच्छामः। सम्यक्। सम्प्रसारणसंज्ञम् इति मूले उक्तं खलु, सम्प्रसारणसंज्ञः स्यात् इति उक्तं खलु। सम्प्रसारणसंज्ञा इति कथयति। ततश्च कथयति, वयं कस्यां स्थितौ इदं विचारयन्तः स्मः? विश्ववाह शसः अस् अवशिष्यते, विश्ववाह अस् इत्यस्यां स्थितौ वयं चिन्तयन्तः स्मः। विश्ववाह इति हकारान्तः शब्दः अस्माभिः गृहीतः वर्तते। हकारान्तान् वयं शब्दान् पठन्तः स्मः इति कारणात्। सम्यक्। कथयति ततश्च वसोः सम्प्रसारणं वचिस्वपीयजादीनां किति इत्यादौ इमानि सम्प्रसारणविधायकानि सूत्राणि वर्तन्ते। वसोः सम्प्रसारणं वचिस्वपीयजादीनां किति इत्यादौ सम्प्रसारणश्रुतौ, सम्प्रसारणशब्दस्य श्रुतौ यणस्थानिकः
इगुपस्थितो भवति। नाम यणस्थानी वर्तते यस्य इकः, तादृशः यणस्थानिकः इक् स्वयमेव अस्याः परिभाषायाः बलात् उपस्थितः भवति इति भावः इत्यर्थः। समीचीनम् इति वर्तते कश्चन विशेषः अत्र कथयति। तत्र आन्तरतम्यात् इकारः, आन्तरतम्यात् यस्य इकारः अर्थात् यकारः यः वर्तते तस्य स्थाने इकारः भवति। आन्तरतम्यात्, आन्तरतम्यान् नाम स्थानसाम्यात्। वकारस्य उकारः, वकारस्य स्थाने उकारः भवति। रेफस्य ऋकारः, यतोहि सर्वत्र आन्तरतम्यं वर्तते, सादृश्यं वर्तते। लस्य लकारः इति ज्ञेयं, लवर्णस्य स्थाने ल इति वर्णः भवति इति च अस्माभिः तत्र ज्ञेयं। सम्यक्। तर्हि एतावता यद्यपि पूर्वम् असकृत् सम्प्रसारणम्, इग्गणसम्प्रसारणम् अथवा सम्प्रसारणम् अस्माभिः श्रुतं, परन्तु सम्प्रसारणसंज्ञाविधायकं सूत्रम् अधुनैव अस्माभिः तत्र पठितम्। समीचीनं। तर्हि एतावता सम्प्रसारणं नाम किं भवति इत्येव पठितम्। अग्रे इदानीं विश्ववाह अस् अर्थात् द्वितीयबहुवचनस्य अस् इत्यवस्थायाम् इतोपि अन्यत् सूत्रं, विशिष्टं सूत्रम् अत्र आरभ्यते। सूत्रं वर्तते एवं: वाह ऊठ् इत्यस्ति। वाह ऊठ् इत्यस्मिन् सूत्रे द्वे पदे स्तः। वाह इत्येकं पदम्, ऊठ् इति च अपरं पदम्। वस्तुतः वाहः इति भवति पदं, तत्र शाकल्यविधिना विसर्गश्रवणं न जायमानं वर्तते। वाहः इति वाह् इत्यस्य षष्ठ्यन्तं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। अङ्गाधिकारस्य इदं सूत्रं वर्तते। षष्ठाध्यायस्य चतुर्थपादस्य प्रथमसूत्रादारभ्य अङ्गस्य इति अधिकारः आरभ्यते। अतः सम्यक्। ऊठ् इति प्रथमान्तमित्युक्तमेव प्रकृते किं किम् अनुवर्तते तद्द्रष्टव्यं। व्याख्याता कथयति। भस्य इत्यधिकृतं भाधिकारे अपि भवति, अङ्गाधिकारोऽपि अत्र वर्तते, भस्य इत्यधिकारोऽपि अत्र अस्ति। कथयति वसोः सम्प्रसारणम् इत्यतः सम्प्रसारणमित्यनुवर्तते। सम्प्रसारणं च किं भवति तद्वयम् अधुनैव ज्ञातवन्तः स्मः। वाह ऊठ् नैव वसोः सम्प्रसारणम् इत्यनुवर्तते। तदनन्तरं कथयति तच्च ऊठ् इत्यत्र अन्वेति। नाम वसः सम्प्रसारणम् इत्यतः यत् सम्प्रसारणम् अनुवर्तते तस्य सम्बन्धः वाह ऊठ् इत्यत्र सूत्रे यद् ऊठ् इति अस्ति तेन सह सम्बन्धः वर्तते, तत्र तस्य अन्वयः वर्तते इति भावः। सम्यक्। तदाह अतः कथयति, किं कथयति, भस्येत्यादिना सूत्रार्थं पश्यन्तु। भस्य वाहः सम्प्रसारणम् ऊठ् स्यात्। भसंज्ञकः यः वर्तते विश्ववाह् इति, तस्य सम्प्रसारणम् ऊठ् इति भवति। सम्यक्। ततः कथयति व्याख्याता सम्प्रसारणमिति तेन वाहः यः यणवकारः तस्य ऊठ् इति लभ्यते। एवं खलु। नाम वाह इत्यत्र यणकः वकारः अस्ति। इग्गणः सम्प्रसारणम् इत्यनेन सूत्रेण तु वकारस्य सम्प्रसारणं कः वर्णः भवति इति किमुक्तम्? उकारः। एवं किल, उकारः भवति इत्युक्तम्।
परन्तु उकारः न अपेक्षितः, ऊकारः अपेक्षितः। वा न वा? ह्रस्वः उकारः न अपेक्षितः, ऊकारः अपेक्षितः। ठकार नाम ऊठ यः वर्तते तत्र ठकारस्य तु इतिसंज्ञा भविष्यति। न च ह्रस्व उकारद्वारा एव दीर्घस्यापि ग्रहणं भविष्यति। कुतः? विधीयमानत्वात्। एवं खलु? अणुदित् सवर्णस्य चा प्रत्ययः अविधीयमानः अण उदित् च इति तत्र उच्यते। नाम अविधीयमानः अण एव स्वसवर्णिनः ग्राहकः भवति। विधीयमानस्तु अण सवर्णं न गृह्णाति इत्यपि वयं जानीमः। अतः सत्यम् इज्ञणः सम्प्रसारणम् इत्यनेन वकारस्य स्थाने उकारः इति सम्प्रसारणवर्णः भवति, परन्तु प्रकृते ह्रस्वः उकारः नापेक्षितः। प्रकृते तु दीर्घः ऊवर्णः एव अपेक्षितः। तदेव कथयति तेन वाहः यण् वकारः तस्य ऊठ् इति लभ्यते। नाम वाहः यः यण् भवति वकारः तस्य स्थाने ऊठ् इति भवति, उकारस्तु न भवति। अग्रे व्याख्याता कथयति सम्प्रसारणम् इत्यनुवृत्तौ अलोन्त्यस्य इति हकारस्य स्यात्। नैव सम्प्रसारणमिति अनुवृत्तौ इति न, अननुवृत्तौ इत्युच्यते। नाम सम्प्रसारणम् इति तत्र वसोः सम्प्रसारणम् इत्यतः यत् स्वीकृतं तद्यदि नोच्येत वाहः ऊठ् इत्येव साक्षात् कथयेम। वाहः ऊठ् सम्प्रसारणं भवति इति यदि न कथयेम, कथयति नाम सम्प्रसारणम् इत्यस्य अननुवृत्तौ, नाम सम्प्रसारणम् इत्यस्य पदस्य अनुवृत्तिम् अत्र यदि न गृह्णीयाम, कथयति अलोन्त्यस्य इति हकारस्य स्यात्। नाम अलोन्त्यस्य इत्यनेन सूत्रेण हकारस्य, नाम अलोन्त्यस्य इति परिभाषायाः उपस्थित्या वाह इत्यत्र, नाम विश्ववाह इत्यत्र अपि वाह यः वर्तते तस्मिन् वाह इत्यत्र यः हकारः वर्तते तस्य अन्त्यस्य स्थाने ऊ इति स्यात्, अर्थात् ऊठ् इति स्यात्, परन्तु तस्य स्थाने न अपेक्षितः, वकारस्य स्थाने एव अपेक्षितः। कथयति तदनुवृत्तौ तु, नाम सम्प्रसारणम् इत्यस्य अनुवृत्तिं यदि स्वीकुर्मः तर्हि तु ऊठः यण् नैव क्षन्तव्यः, ऊठः यण् स्थानिकत्वलाभात्, नाम ऊठ् यः भविष्यति सम्प्रसारणवर्णः सः यणः स्थाने एव भविष्यति, अर्थात् वाह इत्यत्र यः यण् वर्णः वर्तते तस्य स्थाने एव भविष्यति। एवं खलु? कथयति यणस्थानिकत्वलाभात् न अलोन्त्यस्य इति भवति। नाम अलोन्त्यस्य इत्यस्य प्रवृत्तिः न तत्र भवति इति। अग्रे कथयति विश्व ऊ आह अस् इति स्थिते, नाम तर्हि पूर्वं का स्थितिः आसीत्? विश्ववाह अस् इति खलु स्थितिः आसीत्। तत्र वाह इत्यस्य यः वकारः अस्ति यण्भूतः तस्य स्थाने ऊठ् इति इत्याख्यं सम्प्रसारणं कृतं। तर्हि सम्प्रसारणम् इ उ ऋ लृ एते वर्णाः तु भवन्ति, ऊठ् अपि एकप्रकारकं सम्प्रसारणं वर्तते, तच्च वकारस्य स्थाने एव भवति स्थानसाम्यात्। वा न वा? अतः तत्र व इत्यस्य स्थाने, नाम अयं च यः ऊठ् वर्तते किल तस्य ठकारस्य इतसंज्ञा भवति इत्यपि उक्तमेव। अतः तत्र ठकारस्य इतिसंज्ञायाम् ऊ इति अवशिष्यते, स च अस्य वकारस्य स्थाने भविष्यति। वा न वा? अतः तत्र
स्थितिः या लब्धा भवति ऊठ् इति सम्प्रसारणानन्तरं तां स्थितिं व्याख्याता कथयन् अस्ति। पश्यन्तु वाः इत्यत्र व स्थाने ऊ कृतः चेत् एषा स्थितिः लभ्यते। विश्व ऊ आह् अस्, एवं स्थितिः अस्माकं पुरतः उपलब्धा भवति। अस्यां स्थितौ अधुना अग्रिमं कार्यम् अस्माभिः किं कर्तव्यं वर्तते, तत् कार्यम् अग्रे ग्रन्थकारः व्याख्याता इङ्गितं करोति सम्प्रसारणाच्च इति। अर्थात् अग्रे एकं सूत्रं वर्तते, तत् सूत्रम् अस्माभिः पठनीयं वर्तते सम्प्रसारणस्य अस्य विधानात् परम् इति भावः। सम्यक्, तत्र सूत्रमस्ति सम्प्रसारणाच्च। षष्ठाध्यायस्य प्रथमपादस्य तत्र अष्टोत्तरशततमम् इदं सूत्रं भवति सम्प्रसारणाच्च इति। सम्यक्, तत्र सूत्रे द्वे पदे स्तः। सम्प्रसारणात् इति पञ्चम्यन्तं पदं भवति, च इति तु अव्ययपदं भवति। सम्यक्, प्रकृते किं किम् अनुवर्तते इत्यपि तत्र व्याख्याता कथयन्नस्ति। कथयति, इको यणचि इत्यतः अचि इति, अमिपूर्वः इत्यतः पूर्व इति च अनुवर्तते। सम्यक्, एकः पूर्वपरयोः इत्यधिकृतं, नाम तस्य अधिकारः वर्तते। नाम पूर्वस्य परस्य च स्थाने कश्चन एकः एव आदेशः तत्र भविष्यति। सम्यक्, कथयति, तदाह, नाम सूत्रार्थं कथयति। सूत्रार्थं किं कथयति, मूले तत्र व्याख्याता इङ्गितं करोति। सम्प्रसारणात् इत्यादिना मूले पश्यामः। सम्प्रसारणात् अचि इक् वर्णः सम्प्रसारणवर्णाः वर्तन्ते, प्रकृते ऊठ् इति सम्प्रसारणं वर्तते। अतः तस्मात् अच् यदा परतः भवति तदा, सम्यक्, सम्प्रसारणात् अचि पूर्वरूपम् एकादेशः स्यात्। नाम पूर्वरूपम् इत्याख्यम् एकादेशम् अत्र वयं कुर्मः, अथवा पूर्वरूपम् इत्याख्यः एकादेशः अत्र भवति। समीचीनं। पूर्वरूपविषयः च न अस्माकं नूतनः, सन्धिप्रकरणादारभ्य एतत् पूर्वरूपं वयं पठन्तः स्मः। समीचीनं। तर्हि पश्यन्तु, कथयति, विश्व ऊह अस् इति स्थिते। आम्, तर्हि विश्व ऊह इत्यतः अपि पूर्वं का स्थितिः आसीत्, विश्व ऊ आह। तर्हि सम्प्रसारणं किं वर्तते, ऊ वर्तते। ततः परतः कः वर्तते, अच् आ वर्तते। अनयोः द्वयोः स्थाने पूर्वरूपम् इत्याख्यः एकादेशः कः भविष्यति इति चेत् ऊ इत्येव भविष्यति। ऊ आ, अनयोः स्थाने पूर्वस्य एव रूपम् ऊ इत्येव भविष्यति। तर्हि का स्थितिः लब्धा, या स्थितिः लब्धा तां स्थितिं कथयन्नस्ति। किं, विश्व ऊह अस् इति स्थिते आदुगुणमाशङ्क्याः, नाम विश्व ऊ इत्यवस्थायां तत्र आद्गुणः इत्यस्य सूत्रस्य प्रवृत्तिः स्यात्। एवं खलु। तत्र आदुगुणः यदि प्रवृत्तः तर्हि विश्वोः अस् विश्वोहस् इत्यवस्थायां सस्यरूपविसर्गे सति विश्वोहः इति रूपम् अनिष्टम् अस्माकं सविधे लभ्यते। सम्यक्। अतः गुणः न स्यात् इति कृत्वा आह किमाह, एते धत्यूट्स्विति सूत्रं विस्तरेण अस्माभिः पठितं वर्तते, वयं जानीमः।
अतः तत्र ऊठि परतः ए वर्ण तत्र उक्तं खलु अवर्णाद् एजाद्योः एत्येधत्योः ऊठि च परे सः ऊठ एषः वर्तते। यद्यपि तत्र पृष्ठौहः इति उदाहरणं पठितम् आसीत्, तत्रापि एषा एव गतिः, तत्रापि वाह इत्येव अन्ते लभ्यते। सम्यक्। तत्र यद्यपि इदं वर्तते, तत्र यद्यपि उदाहरणान्तरं वर्तते, परन्तु ऊठ् तु समानः, ऊठ् तु उभयत्रापि समानः एव वर्तते। अतः प्रकृते आदुगुणः इति गुणस्य अपवादः ऊठ् इति प्रवृत्तः भवति। सम्यक्। अतः नाम आदुगुणस्य अपवादः अपवादभूता वृद्धिः प्रवृत्ता भवति। ऊठ् इति अपवादः वृद्धिः प्रवृत्ता भवति। यतः विश्व ऊह् इत्यवस्थायाम् अकारात् नाम विश्व इत्यत्र यः अवर्णः वर्तते तस्मात् अकारात् परतः ऊठः उ अस्ति, अतः वृद्धिः भविष्यति। सम्यक् कथयति अनेन गुणापवादः वृद्धिरिति शेषः। तर्हि पूर्वपरयोस्थाने गुणः न वृद्धिः भविष्यति। वृद्धिवर्णः च कः औ इति आगमिष्यति आन्तरतम्यात्। अतः विश्वौह् अस् विश्वौहस् सस्य रुत्वे विसर्गे सति विश्वौहः इति प्रयोगः तत्र सिद्धः भवति। सम्यक्। तर्हि द्वितीयाविभक्तेः बहुवचने विश्वाहः इति न, परन्तु विश्वौहः इति प्रयोगः भवति इति अस्माभिः अत्र अवधेयम्। एते च विधयः सुष्ठु तत्र स्मर्तव्याः। सम्यक्। ततः अग्रे कथयति इत्यादि इति। ततः पूर्वं तृतीयाविभक्तेः एकवचनस्यापि रूपं व्याख्याता दत्तवान् अस्ति विश्वौहा इति। नाम विश्वाह् ता तस्य आ अवशिष्यते। वाह उठ संप्रसारणाच्च पूर्वरूपम् एत्येधत्यूट् इति वृद्धिः विश्वौह् नाम अजादिविभक्तिः यत्र यत्र परतः लप्स्यते तत्र तत्र सर्वत्रापि विश्वौह् इत्येव शब्दः तत्र अवगन्तव्यः। अग्रे विद्यमाना अजादिविभक्तिः या वर्तते सा तेन सह योजनीया तावदेव। अतः विश्वौहा इति रूपं तृतीयाविभक्तेः एकवचने सिद्धं भवति। इत्यादि इति तर्हि नाम द्विवचने अन्यानि रूपाणि कथं भवन्ति तानि अपि द्रष्टव्यानि खलु। अतः तद्विषये अग्रे कथयति विश्ववाड्भ्यां नाम तदेव होढः इति भवति। ततश्च जष्ट्वेन हकारस्य ढकारस्य डकारः लभ्यते। घत्वप्रसङ्गस्तु नास्ति। अतः विश्ववाड्भ्याम् इति रूपं सिद्धं भवति। बहुवचने विश्ववाड्भिः इति रूपं सिद्धं भवति। सम्यक्। चतुर्थी विभक्तेः एकवचने विश्वौहे इति रूपं व्याख्यात्र विश्ववाड्भ्यः इति पूर्वं लिखितं पश्चात् लेखनीयं वस्तुतः। यतः चतुर्थी बहुवचनं हि तत्। यतः एकवचनस्य उदाहरणं पश्चात् वदन्नस्ति चतुर्थ्याः किं विश्वौहे। बहुवचनस्य तु पूर्वम् उक्तवान्। क्रमः एव आश्रयणीयः यदि तर्हि विश्ववाड्भ्यः इति पश्चात् वक्तव्यम्। अस्तु अस्माभिः स्वयम् अवगन्तुं शक्यते। तर्हि विश्वौहे इति चतुर्थी विभक्तेः एकवचनं भवति। ततश्च द्विवचने विश्ववाड्भ्याम् इति पूर्ववत्, बहुवचने विश्ववाड्भ्यः इति रूपम्
इति चतुर्थी। पंचमी विभक्तेः एकवचने अजादिविभक्तिः परतः वर्तते, अतः ऊट् सम्प्रसारणं भविष्यति, सम्प्रसारणाच्च पूर्वरूपं भविष्यति। वृद्ध्यादिकं कृत्वा विश्वौह अस् विश्वौहस् सस्य ऋत्वविसर्गे सति विश्वौहः इति रूपं सिद्धं भवति। सम्यक्। ततः द्विवचने विश्ववाड्भ्यां, बहुवचने विश्ववाड्भ्यः। षष्ठीविभक्तेः एकवचने विश्वौहः इत्येव रूपं भवति, यथा अजादिविभक्तिः परतः वर्तते ङस्, अतः। द्विवचने ओसि परतः अपि सम्प्रसारणादिकं भविष्यति। विश्वौहोस् सस्य ऋत्वविसर्गे सति विश्वौहोः इति रूपम् अत्र लभ्यते। बहुवचने अपि अजादिविभक्तिः परतः भवति, अतः ऊठ् सम्प्रसारणम् इत्यादिकं सर्वं भविष्यति। आम् विश्वौह आम् मेलनेन विश्वौहाम् इति रूपं षष्ठीविभक्तेः बहुवचने लप्स्यते। सप्तमीविभक्तेः एकवचने विश्वौहि इति रूपं भवति। अजादिविभक्तिः परतः भवति, अतः तत्र सम्प्रसारणादिकं भवति। द्विवचने विश्वौहोः, ओसि परतः सस्य ऋत्वविसर्गे सति विश्वौहोः इति भवति। बहुवचने तत्र रूपद्वयं, विश्ववाट्सु विश्ववाट्सु, यथा लिह शब्दस्य तत्र धुटः विकल्पत्वेन रूपद्वयं साधितं, तद्वदत्रापि विश्ववाट्सु विश्ववाट्सु इति रूपद्वयं भवति। सम्यक्। इति एतावान् विशेषः विश्ववाह् इति शब्दे भवति। सम्यक्। यद्यपि ऊठ् अत्र एव भवति इति नास्ति, पृष्ठवाह् इति शब्दः अपि अग्रे भवेत्। पृष्ठौः, पृष्ठवाट्, पृष्ठवाट् इत्यादयः शब्दाः साधनीयाः यदा स्युः तत्रापि तस्य प्रवृत्तिः भवेत्। सम्प्रसारणाच्च इति अत्रैव सूत्रं प्रयुक्तं भवति इति न, अनेकं लक्ष्यं तादृशम्, अनेकम् उदाहरणं तादृशम् अग्रे, अथवा अनेकं स्थलं तादृशं लक्ष्यते यत्र सम्प्रसारणाच्च इत्यस्य अपेक्षा भविष्यति। एते धत्यूट्सु इत्यस्य तु भवन्तः अत्र पश्यन्तः एव सन्ति उपस्थितिं। समीचीनम्। इति अत्र विशेषः दृष्टः। इदानीम् अस्माभिः अग्रे अत्र प्रवेष्टव्यं वर्तते। अग्रे कः विचारः ग्रन्थकारेण व्याख्यात्रा वा उपस्थाप्यमानः वर्तते तदपि द्रष्टव्यं। सम्यक्। एतत् सम्बद्धः एव विचारः अस्ति, एतत् शब्दसम्बद्धः एव विचारः वर्तते, परन्तु तत्र किम् उच्यमानम् अस्ति इति द्रष्टव्यं वर्तते। तथा हि कथयति व्याख्याता, ननु वहश्च इति ण्विविधौ छन्दसि सः इत्यतः छन्दसि इति केचिद् अनुवर्तयन्ति। अर्थात् ण्विप्रत्ययः खलु विहितः अस्माभिः, तत्र विश्वम् इति उपपदे सति वहश्च इत्यनेन ण्विः इति प्रत्ययस्य विधानं कृतं, तत्र इदम् इदानीम् उच्यमानं वर्तते, तस्मिन् सन्दर्भे इदम् उच्यमानं वर्तते। कथयति इति ण्विविधौ छन्दसि सः इत्यतः छन्दसि इति केचित् अनुवर्तयन्ति, नाम तत्र छन्दसि इत्यस्य अनुवर्तनं भवति इति कथयन्ति। कथयति तन्मते, नाम ते ये केचित् वर्तन्ते तेषां मते, तन्मते विश्ववाह शब्दस्य लोके कथं प्रयोगः इत्यत आह। तर्हि लोके अयं प्रयोगः कथं वा व्यवह्रियेत? यदि लोके एव अयं न व्यवह्रियेत तर्हि कथम् अत्र लौकिकप्रक्रियायां भवता अस्य शब्दस्य विषये व्याख्यानं कृतं? भवता तु वैदिकप्रकरणं पृथगेव रचितं वर्तते, तस्मिन् प्रकरणे एव अस्य शब्दस्य विषये कथनम् उचितं खलु इति प्रश्नः वर्तते ग्रन्थकारस्य कृते, अथवा किञ्चन अभिमतम् अत्र प्रस्तूयमानं वर्तते। कथयति छन्दस्येव णिरिति पक्षे, उपरि उक्तं खलु छन्दस्येव णिः इति पक्षे णिजन्ताद्विच् विकथ्यते। कथयति छन्दस्येव णिः इति पक्षे
णिजन्तात् विच् इति अर्थात् यदि छन्दसि एव णिप्रत्ययः भवति इति यदि कोऽपि कथयति तर्हि वयं प्रकारान्तरेण अपि अस्य शब्दस्य सिद्धिं कर्तुं शक्नुमः। कथम् इति चेत् णिजन्तात् विच्, अत्र णिजन्तात् विच् इति प्रत्ययं कुर्मः। णिप्रत्ययं न कुर्मः, कृत्प्रत्ययं णिप्रत्ययं न स्वीकुर्मः, विच् इत्येव स्वीकुर्मः। तत्र कथयति व्याख्याता, विश्वं वाहयति इत्यर्थे वाह इति ण्यन्तात्, एवं खलु, नाम वह इति भवति वस्तुतः, परन्तु णिजि परतः अतोपधायाः इत्यनेन उपधः वृद्धौ वाह इति खलु स्थितिः लभ्यते। तत्र इदमुच्यमानं वर्तते। वाह इति ण्यन्तात् अन्येभ्योऽपि दृश्यते इति विचि, अन्येभ्यो दृश्यते इत्यनेन तत्र विच् विधीयते। नेड् वशीकृति इति इडभावे तत्र स्थितिः का जायते? स्थितिः जायते विश्ववाह विच्, नाम नेड् वशीकृति नाम एतेन, नाम तत्र विच् यः वर्तते, विचः इडागमः अत्र प्राप्यमाणः भवति आर्धधातुकस्य इडबलादेः इत्यनेन, परन्तु तस्य इड् निषेधः क्रियते। सम्यक्, इडपि न भवति। तर्हि विश्ववाह विच्, एवं खलु, परन्तु विश्ववाह इ विच्, नाम ण्यन्तात् विच् कृतः वर्तते। अत्र इदं स्मर्तव्यं। णिच् च अत्र हेतुमण्णिच्, हेतुमति च इत्यनेन णिच् अत्र अवगन्तव्यः। सम्यक्, कथयति अपृक्तलोपे, अर्थात् अपृक्तभूतः यः वकारः, अर्थात् एषः क्रियते खलु विच् इति प्रत्ययः, तस्य चकारस्यापि संज्ञा भवति, इकारस्यापि संज्ञा भवति, वकारः एव अवशिष्यते। सम्यक्, तस्य लोपः वेरपृक्तस्य इत्यनेन लोपः भवति। अपृक्तलोपे नाम वेरपृक्तस्य इत्येव। अग्रे कथयति उपपदसमासे विश्वाः इति अणेर्लोपः अपि ततः पूर्वमुक्तं उक्तः। सः केन? अणेर्णिटि, अग्रे पठिष्यते। अनिडादौ आर्धधातुके परतः अणेर्लोपः भवति। सम्यक्, उपपदसमासे विश्वाः विश्वाः शब्दः लोके प्रयोगार्हः। अस्तु, णिप्रत्ययः छन्दस्येव, नाम वेदे एव भवति, न स्वीकुर्मः णिप्रत्ययं, विचं स्वीकुर्मः, ण्यन्तात् विचं कुर्मः। एवमपि प्रकारान्तरेण किञ्चित्, नाम अर्थभेदः भवेत्, वाहयति इति अर्थः भवेत्, परन्तु ण्यन्तताम् एव अत्र स्वीकुर्मः। अतः किञ्च णिजन्तात् विच् प्रत्ययः तु छन्दस्येव भवति इति तु नास्ति। अयन्तु तत्र लोके प्रयोगम् अर्हति, यतः तत्र तादृशः निषेधः यः कोऽपि नास्ति एव। एवं खलु इति तत्र युक्त्यन्तरं प्रदर्शितं। युक्त्यन्तरं तु प्रदर्शितं, परन्तु अत्र कश्चन विचारः इतोपि अस्ति। तत् किं कथयति अग्रे इति चेत्, किन्तु तस्य ऊढ न भवति इति कथयति। नाम यया रीत्या विश्ववाह इति शब्दः अधुनैव साधितः अस्माभिः, नाम ण्यन्तात् विचि सति, पुनः मध्ये आर्धधातुकस्य इडबलादे इति इडागमः प्राप्यमाणः आसीत्, परन्तु सोऽपि न भवति इत्युक्तम्। एवं खलु, ऊढ न भवति। कुतः? अग्रे कथयति अचः परस्मिन् इति णिलोपस्य स्थानिवत्वेन शसि तस्य भत्वा भावात् इति। यतोहि ऊढ इति कर्तव्यं, परन्तु केन भवेत्? वाह ऊढ इत्यनेन भवेत्। एवं खलु, तस्य सूत्रार्थः कः? भस्य वाहः सम्प्रसारणम् ऊढ स्यात् इति सूत्रार्थः। एवं किल। तर्हि अत्र कथयति, पश्यन्तु, अचः परस्मिन् इति णिलोपस्य, नाम अचः परस्मिन् पूर्वविधौ, एवं खलु, णेर्णिटि इत्यनेन णेः लोपः कृतः। णिलोपस्य स्थानिवत्वेन शसि, नाम तस्य स्थानिवद्भावेन लोपः णिद्वद् तत्र नाम णेः
धर्मं प्राप्नोति, णिवत् भवति, णिद्वत् भावं प्राप्नोति इति, एवं खलु। शसि तस्य भत्वाभावात्, तर्हि शसि परतः विश्ववाह इत्यस्य भत्वं न लप्स्यते, णिचः व्यवधानात्। स्थानिवद्भावश्च तत्र अचः परस्मिन् पूर्वविधौ इत्यनेन लप्स्यते, एवं खलु। तर्हि विचि सति एषा समस्या अस्ति इति कथयति। तर्हि अग्रे इतोपि कथयति सः, नाम अस्माकं व्याख्याता, नाम मूलकारेण यत् समाधानं दत्तं तत् समाधानादपि नाम तेन नाम विचा अपि अस्य सिद्धिः न भवति लोके, तर्हि सः अन्यत् एकं समाधानं यच्छन् अस्ति। कथयति वाहयतेः क्विपि, क्विप् विधीयताम्। कथयति विश्ववाहशब्दस्य तु ऊठनिर्बाधः एव, नाम णिजन्तात् विच् मास्तु, णिजन्तात् क्विप् क्रियताम्। क्विप् तु भवति, कर्तरि क्विब् अपि भवति, एवं खलु। कथयति वाहयतेः क्विपि, वाहयतेः नाम वाहि इति णिजन्तः यः धातुः वर्तते तस्य ष्टिपानिर्देशः कृतः अस्ति, तावदेव। कथयति विश्ववाह, अत्र विश्व एतस्य उपरि अनुस्वारः एव दृश्यते, तन्नास्ति मम पुस्तके, भवतां पुस्तके यदि नास्ति तर्हि चिन्ता नास्ति। आम्, पश्यन्तु, विश्ववाहशब्दस्य तु ऊठ् निर्बाधः, तदा तु अस्य शब्दस्य ऊठ् इति आदेशः निर्बाधः भवति, निर्बाधः एव। कुतः? कथयति कौलुप्तन्नस्थानिवत्, नाम कौलुप्तं न स्थानिवत्, नाम क्विपि परतः यल्लुप्तं भवति तत् स्थानिवत् भावं न प्राप्नोति। क्विपि परतः लुप्तः, कः लुप्तः? णिच् लुप्तः, णेरणिट् इत्यनेन। सः स्थाने नाम तस्य यः आदेशः लोपादेशः जातः सः स्थानिवद्भावं न प्राप्नोति, कौलुप्तं न स्थानिवत् इति वार्तिकद्वारा। कथयति णिलोपस्य णिलोपस्य स्थानिवत्वाभावेन तस्य भत्वानपायात्, नाम तस्य तर्हि भत्वस्य अनपायः भवति, भत्वस्य अपायः भवितुं नार्हति, नाम भसंज्ञा तथैव स्थास्यति। तस्मात् ऊठः कृते अवसरः नितान्तम् अस्ति एव। कथयति अत एव विभाषापूर्वाण्णः पराण्णाभ्याम् इति सूत्रे पृष्ठौहः आगतं पृष्ठवाड्रूप्यम् इति इति लौकिकविग्रहवाक्ये, लौकिकविग्रहं किमस्ति? पृष्ठौहः आगतम् इति वाक्ये पृष्ठौहः इति प्रयोगः सङ्गच्छते, नाम अतः एव पृष्ठौहः इति प्रयोगः तत्र सूत्रे कृतः वर्तते। भाष्यस्य प्रायः प्रसङ्गः अयं, तत्र अयं प्रयोगः अत एव तत्र सङ्गच्छते इति भावः, एवं खलु। अतः क्विपि सति तु यः कोऽपि दोषः नास्ति, भाष्ये कृतः प्रयोगः अपि तत्र सङ्गच्छते इति। अग्रे कथयति क्वचित् पुस्तके छन्दस्येव णिः इति प्रामाणिकाः इति पठ्यते, नाम मूलपुस्तके छन्दस्येव णिः इति अस्ति खलु, तत्र अतिरिक्तमपि उच्यते, दृश्यते। छन्दस्येव णिः इति प्रमाणिकाः इति कथयति। वस्तुतः प्रामाणिकाः इति कथनीयं, प्रमाणिकाः इति कुतः? अथवा अपि च अत्र संहिता नापेक्षिता खलु इति, तदनन्तरम् असंहितां कृत्वा ततः परं प्रामाणिकाः इति कथनीयम्। अतः एतद् अत्र किञ्चित् पाठभेदः द्रष्टव्यः। णिः इत्यप्रामाणिकाः इति वा वक्तव्यम्, अथवा णिः इति प्रामाणिकाः इति चेत् तर्हि विच्छिद्य एतदनन्तरं च आ इति पठनीयः। नाम यदि इति प्रामाणिकाः इति कथयामः तर्हि प्रामाणिकाः आचार्याः तथा कथयन्ति इति वा तत्र वक्तव्यं, पठनीयम् इति पठ्यते। कथयति वस्तुतः प्रामाणिकाः इत्येव स्यात्। कथयति कव्यपुरीषपुरीष्येषु कथयति इत्याद्युत्तरसूत्रे तदनुवृत्तेः आवश्यकत्वात् इति तदाशयः। नाम कव्यपुरीषपुरीष्येषु ण्युट् इत्यत्र णि इत्यस्य अनुवृत्तिः अपेक्षिता, अतः वहश्च इत्यत्रापि णिः इति भवति, नाम तत्र छन्दसि एव भवति इति, तत्र छन्दसि इत्यस्य अनुवर्तनं तत्र भवत्येव इति उच्यते। कुतः? यतः उत्तरसूत्रे अपि तस्य अपेक्षा अस्ति इति। समीचीनम् इति
अद्यतनपाठे एतावानेव विशेषः भवतु। अत्र तृतीयातः आरभ्य यानि अन्यानि रूपाणि भवन्ति तेषां विषये अपि अथवा तानि सर्वाणि रूपाणि दृष्टानि अस्माभिः अद्य। सत्यं, विश्ववाहशब्दस्य तु सर्वाणि अपि रूपाणि अस्माभिः दृष्टान्येव। तर्हि अग्रिमं शब्दमादाय अग्रिमे पाठे वयं विमर्शं करिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अयं तत्र पञ्चमः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।